నారాయణీయం దశకం 99 విష్ణోర్వీర్యాణి కో వా కథయతు ధరణిః కచ్చరేణోన్మిమీతే యస్యైవాంఘ్రిత్రయేణ త్రిజగదభిమితం మోదతే పూర్ణసంపత్ యోऽసౌ విశ్వాని దత్తే ప్రియమిహ పరమం ధామ తస్యాభియాయాం त्वद्भक्ता यत्र माद्यन्त्या ऋतरसमरन्दस्य यत्र प्रवाहः आद्यायाशेषकर्त्रे प्रतिनिमिषनवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवेय प्रदिशति हविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्म यो वा महदिह महतो वर्णयेत् सोऽयमेव प्रेतः पूर्णो यशोभिः त्वरितमभिसरेत् प्राप्यमन्ते पदन्ते हे स्तोतारः कवीन्द्र स्तमिह खलु यथा चेतयद्वेतदैव व्यक्तं वेदस्य सारं प्रणुवत जननोपातलीला कथाभिः ज्ञानं तच्चास्य नामान्यखिल सुखकराणीति सङ्कीर्तयध्वं हे विष्णो कीर्तनाद्यै स्तव खलु महतस्तत्त्वबोधं भजेयं विष्णो कर्माणि सम्पश्यत मनसि सदा यैः सधर्मानबध्नात् ज्ञानेन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोत् क्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं विप्रेन्द्राः जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतस्त्वन्मोहिम्नो वसानं देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम संसामि विष्णो तं त्वां संस्तौमि नानाविधनुति वचनैरस्य लोकत्रयस्य प्यूर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे ददुस्त्वां यत्र त्वय्येव जीवा जलशयन हरे सङ्गत ऐक्यमापन् तस्याजस्य प्रभोते विनिहितमभवत् पद्ममेकं हि नाभौ दिक्पत्रं यत्किलाहुः कनकधरणिभृत्कर्णिकं लोकरूपं हे लोका विष्णुरेतद् भुवनमजनयत्तन्न जानीथ यूयं युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपं निहारप्रख्यमाया परिवृतमनसो मोहिता नामरूपैः प्राणप्रीत्यैकतृप्ताक्षरथा मखपराहन्तने च मुकुन्दे मूर्ध्नामक्ष्णां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देवान्द्रियादिषु विष्णो ह्युद्गतत्वात् अमृतसुखरसं चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दददपि च ततो निर्गतानन्तशुद्धा ज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपितावान् किमन्यत् स्तोकस्ते भाग एवाखिल भुवनतया दृश्यते त्र्यंशः कल्पं भूयिष्ठं सान्द्रमोधात्मकमुपरि ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्त्वं व्यक्तं चाप्येतदेव स्फुटममृतरसाम्भोधिकल्लोलतुल्यं सर्वोत्कृष्टामद्विष्टं तदिह गुणरसेनैव चित्तं हरन्ति मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां सर्वरोगात् पवनपुरपते पाहि मां सर्वरोगात्
నారాయణ అఖిల గురో భగవన్నమస్తే.